इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। भारतेन संयुक्त राष्ट्र संघस्य कार्यक्रमे आतंकवादस्य समर्थनार्थं पाकिस्तानं प्रति दृढतया उक्तं यत् इस्लामाबादः जम्मू कश्मीरे पारे सिम्नी आतंकवादिनां निरन्तरम् आतंकीय गतिविधीन् स्थगयेत्। निर्वाचनायोगः आगामिनं लोकसभा निर्वाचनं पर्यावरणहितैषणं कर्तुं प्रयासरतः वर्तते। कांग्रेस दलेन लोकसभा निर्वाचनाय 5 प्रत्याशिनां षष्ठतमा सूची प्राख्यापिता। मध्यप्रदेशस्य उज्जैन महाकाल मन्दिरे दुरापन्नेन अग्निप्रकोपेण न्यूनातिन्यूनं 14 जनाः घातिताः। अपि च IPL क्रिकेट क्रीडायाम् अद्य बेंगलुरु नगरस्य एम चिन्नास्वामी क्रीडाङ्गणे रॉयल चैलेंजर्स बेंगलुरु दलं पंजाब किंग्स दलेन सह स्पर्धिष्यते। अथ वार्ताः विस्तरेण। भारतेन आतंकवादस्य समर्थनार्थं पाकिस्तानं प्रति दृढतया उक्तं यत् इस्लामाबादः जम्मू कश्मीरे पारे सिम्नी आतंकवादिनां निरन्तरम् आतंकीय गतिविधीन् स्थगयेत्। नवदिल्ली द्वारा उक्तं यत् इस्लामाबादस्य आतंकवादिनाम् आश्रयत्वेन सहायताप्रदातृत्वेन सक्रियरूपेण च समर्थनकर्तृत्वेन इति स्थापितः इतिहासः। उक्तवक्तव्यं राज्यसभायाः उपाध्यक्षः हरिवंशः पाकिस्तानं विरुध्य उत्तरदानस्य अधिकारे ह्यः जिनेवा नगरे अंतर्संसदीय संघस्य 48 सभायाम् उक्तवान्। सः अवदत् यत् संयुक्त राष्ट्र संघस्य सुरक्षा परिषद् द्वारा निषिद्धानां बृहत्तमानाम् आतंकवादिनां मध्ये एकस्य आतिथ्यं कृत्वा पूर्वमेव पाकिस्तानस्य अनादरपूर्णः अभिलेखः वर्तते। सः अवदत् यत् वैश्विक आतंकस्य प्रमुखः ओसामा बिन लादेनः अपि पाकिस्ताने एव प्राप्तः। भारतीय क्षेत्रस्य विषये पाकिस्तानस्य टिप्पणीम् अस्वीकृत्य हरिवंशः अवदत् यत् अस्य देशस्य लोकतन्त्रस्य अभिलेखः नीचतमः वर्तते। सः एव एतत् सम्बद्धं व्याख्यानं कर्तुं यदा प्रभवति तदेव हास्यकरमिति। सः प्रतिपादितवान् यत् भारतं विश्वस्य बृहत्तमं लोकतन्त्रम् अस्ति तथा च बहवः देशाः भारतीय प्रजातन्त्रम् अनुकुर्वन्ति। जम्मू कश्मीरं लद्दाखं च भारतस्य अभिन्नं भागं वर्णयन् उपाध्यक्षः अवदत् यत् कस्यचित् वाक्पटुतायाः प्रचारस्य च परिमाणम् एतत् तथ्यम् अतिक्रामयितुं न शक्नोति। निर्वाचनायोगः आगामिनं लोकसभा निर्वाचनं पर्यावरणहितैषणं कर्तुं प्रयासरतः वर्तते। निर्वाचनायोगेन निर्वाचनस्य राजनैतिक दलसहितेभ्यः सर्वेभ्यः हितधारकेभ्यः लोकसभा निर्वाचनकाले कर्गदस्य उपयोगं न्यूनीकर्तुं परामृष्टम्। तदनन्तरं निर्वाचनकाले इलेक्ट्रॉनिक संचारविधिं प्रोत्साहयितुं निर्देशाः अपि निर्गताः सन्ति। आयोगेन निर्वाचनयन्त्राणि राजनैतिकदलानि च एकवारम् उपयोगस्य प्लास्टिकं पूर्णतया परिहर्तुं परामृष्टानि। लोकसभा विधानसभा निर्वाचनेषु च पर्यावरण अनुकूल निर्वाचनस्य समये पृथक् संग्रहण कोशः समुचित चिह्नानि च सुनिश्चेतुम् उक्तमस्ति। सर्वविधस्य अपशिष्टस्य पर्याप्त निष्कासन सुविधाः सुनिश्चित्य परिवहनार्थं पर्यावरण अनुकूल वाहनानां प्रचारः अपि निर्वाचनकाले भवेदिति प्रकाशितमस्ति। प्रचार कार्यक्रमेषु नवीकरणीय ऊर्जायाः उपयोगं प्रोत्साहयितुं राजनैतिक दलेभ्यः निर्देशाः प्रदत्ताः सन्ति। कांग्रेस दलेन लोकसभा निर्वाचनाय 5 प्रत्याशिनां षष्ठतमा सूची प्रख्यापिता। राजस्थानस्य कोटातः प्रहलाद गुंजालः, अजमेरतः रामचंद्र चौधरी, राजसमंद निर्वाचन क्षेत्रतः सुदर्शन रावतः एते प्रत्याशिनः समुद्घोषिताः। तमिलनाडु राज्यस्य तिरुनवल्ली क्षेत्रात् विधिवेत्ता सी रॉबर्ट ब्रूस प्रत्याशित्वेन घोषितः। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र तथा न्यूज ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। वर्णोत्सवः होल्योत्सवः अद्य सम्पूर्णे देशे सोत्साहम् आमन्यते।
अयम् उत्सवः शुभस्य दुष्टतायाः उपरि विजयस्य सूचकत्वेन आमन्यते। वसंत ऋतोः आगमनस्य च परिचायकः अयम् उत्सवः। अस्मिन् दिने जनाः परस्परं वर्णं प्रयोजयन्ति, अभिवादनस्य आदानं प्रदानं च कुर्वन्ति, मिष्टान्नस्य आस्वादनं चैव कुर्वन्ति, वृद्धानाम् आशीर्वादं याचन्ते। राष्ट्रपतिः पदासीना श्रीमती द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखरः च होली उत्सवे देशवासिनाम् अभिवादनं कृतवन्तौ। सामाजिक संचार माध्यमैः राष्ट्रपतिः उक्तवती, होली भारतस्य अमूल्य सांस्कृतिक न्यासस्य साक्षात् जीवत् स्वरूपं सद्भावस्य च उत्सवः अस्ति। वर्णपर्वणा देशवासिनां मध्ये प्रेम्णः भ्रातृत्वस्य च भावः अधिकः सुदृढः भविष्यति। सर्वेषां जीवने सुखं समृद्धिं च आनेष्यति अयम् उत्सवः इति सा आशां प्रकटितवती। उपराष्ट्रपतिः अवदत् यत् होली जनानां कृते स्वबन्धनस्य कायाकल्पस्य, वसन्तस्य आगमनस्य, स्वागतस्य च मार्मिक सन्धिरूपेण कार्यं करोति। तेन इदमपि उक्तं यत् अस्मिन् पर्वणि जीवनस्य उत्सवः प्रकृतेः प्राचुर्यं च मूर्तिरूपेण विद्यमानमस्ति। धनखर महोदयः अवदत्, होली वर्णाः जनानां जीवनं सुखेन आशा सौहार्देन च पूरयन्तु। मध्यप्रदेशस्य उज्जैन महाकाल मन्दिरे दुरापन्नेन अग्निप्रकोपेण न्यूनातिन्यूनं 14 जनाः घातिताः। मध्यप्रदेशे अद्य प्रातः उज्जैन नगरस्य महाकालेश्वर मन्दिरस्य अभयारण्ये अग्निः प्रज्वालितः। भस्म आरात्रिकाले एषा दुर्घटना घटिता। अस्यां दुर्घटनायां पुरोहित सहिताः 14 जनाः घातिताः सन्ति। भारतस्य वातावरण विज्ञान विभागेन पूर्वोत्तर भारतस्य उपहिमालयं, पश्चिमबंगस्य, सिक्किमस्य च उपरि श्वः यावत् वर्षाणां वज्रपातस्य च गतिविधयः निरन्तरं भविष्यति इति पूर्वानुमानं कृतमस्ति। अरुणाचल प्रदेशस्य उपरि अधिकांश स्थानेषु, जम्मू कश्मीर, लद्दाख, गिलगित, बाल्टिस्तान, मुजफ्फराबादानाम् उपरि बहुषु स्थानेषु, उत्तराखण्डस्य, हिमाचल प्रदेशस्य उपहिमालयं, पश्चिमबंगस्य, सिक्किमस्य च उपरि एकान्तस्थानेषु च अल्पतो मध्यमवृष्टेः अनुमानमस्ति। कर्मचारी भविष्य निधि संघटनम् EPFO इत्यनेन अस्य वर्षस्य जनवरी मासे 2016 लक्ष परिमिताः कर्मचारिणः योजिताः। EPFO इत्यस्य अन्तर्वैतनिक विवरणानुसारम् अस्य वर्षस्य जनवरी मासे प्रायः 8,000 लक्ष परिमिताः नवीन सदस्याः नामाङ्किताः। केन्द्रीय श्रम मंत्रालयस्य विवरणानुसारम् इदमपि ज्ञायते यत् अस्मिन् समये 18 आयुवर्गतः 25 वर्षाणाम् आयुर्वर्गस्य 56% मिताः जनाः सम्मिलिताः संजाताः। विश्लेषणेन ज्ञायते यत् 8,000 लक्ष नवीन सदस्यानां मध्ये 5,000 लक्ष परिमिताः नवीन महिला कर्मचारिणः सन्ति। अथ क्रीडावार्ताः। IPL क्रिकेट क्रीडायाम् अद्य बेंगलुरु नगरस्य M चिन्नास्वामी क्रीडाङ्गणे रॉयल चैलेंजर्स बेंगलुरु दलं पंजाब किंग्स दलेन समं स्पर्धिष्यते। स्पर्धायाः अस्याः आरम्भः सायं 7:30 भविष्यति। गतरात्रौ जयपुरे राजस्थान रॉयल्स दलेन लखनऊ सुपर जायंट्स दलं 20 धावनाङ्कैः पराजितम्। अन्ते मुख्यवार्ताः पुनरेकवारम्। भारतेन संयुक्त राष्ट्र संघस्य कार्यक्रमे आतंकवादस्य समर्थनार्थं पाकिस्तानं प्रति दृढतया उक्तं यत् इस्लामाबादः जम्मू कश्मीरे पारे सीम्नि आतंकवादीनां निरन्तरम् आतंकीय गतिविधीन् स्थगयेत्। निर्वाचनायोगः आगामिनं लोकसभा निर्वाचनं पर्यावरणहितैषिणं कर्तुं प्रयासरतः वर्तते। कांग्रेस दलेन लोकसभा निर्वाचनाय 5 प्रत्याशिनां 6ठतमा सूची प्राख्यापिता। मध्यप्रदेशस्य उज्जैन महाकाल मन्दिरे दुरापन्नेन अग्निप्रकोपेण न्यूनातिन्यूनं 14 जनाः घातिताः। अपि च IPL क्रिकेट क्रीडायाम् अद्य बेंगलुरु नगरस्य M चिन्नास्वामी क्रीडाङ्गणे रॉयल चैलेंजर्स बेंगलुरु दलं पंजाब किंग्स दलेन समं स्पर्धिष्यते इति वार्ताः।